स्थौ कञ्चित् सकालञ्च मुनिनाथेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे तस्थौ कञ्चित् सकालञ्च मुनिनाथेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सो तत्र मम त्वाकृष्टमानसः

मदभृत्यै स्थैर्य सव्रत्यै धर्मतप नवा न जाने सप्रधानो मे शूरो हस्ति सदा मदह मम वैरी वशं यातः कान् भोगानुपलक्ष्यते न जाने सप्रधानो मे शूरो हस्ति सदा मदह मम वैरिवशै्यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्तेऽद्य कुर्वन्त्यन्यमहीभृतां ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवन्तेद्य कुर्वन्त्यन्यमहीभ्रताम् असम्यग् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितसोऽति दुःखेन क्षयङ्कोशो गमिष्यति असम्यग् व्ययशीलैस्तै सततं व्ययम् सञ्चितः सोऽति दुःखेन क्षयन् कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकन्ददर्शसः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैशमेकन्ददशः सपृष्टस्तेन कस्त्वम्भो हेतुश्चागमनेत्रकः सशोक इव कस्मा दुर्मना इव लक्ष्यसे हेतुश्चागमनेत्रकः सशोक इव दुर्मना इव लक्ष्यसे <región> इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाचसतं वैष्यः प्रश्रयावनतो नृपम् इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोधितं प्रत्युवाचशतं वैश्यःप्रश्रयावनतो नृपम् why is she a water